श्रीमद्भगवद्गीतापारायणम् अथ प्रथमोऽध्यायः अर्जुनविषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानेकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मों व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युवाधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरिजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथा। अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थतां ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामा विकर्णश्च सौमिदत्तिस्तदैव च अन्ये च बहुवस्तूरा मदध्ये त्यक्तजीविताः नानाशस्त्रप्रहरणा सर्वे युद्धविशारदा। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं सर्वाप्तं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यदा भागमवस्थिता भीष्मनेनाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनोजोच्छै शङ्खदद्भौ प्रतिपपवान्। ततः शङ्काश्च भैर्यश्च पणवानगोमुखा सहसैवाभ्यहन्यन्त सशब्दस्तुमुलो अभवतु। ततः सवितेर्यैर्युक्तैः महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदुत्रः। पाञ्चजन्यः कृषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पकौ कौश्यश्च काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टुद्युम्नो विराटस्य सात्विकिश्च पराजितः। द्रुपदो द्रौपदेयाश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहुः शङ्खां दद्मुः पृथक् पृथक्। सघोषा धातराष्ट्राणां हृदयानि व्यधारयतु नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्। अदव्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वज प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम पाण्डवा। अर्जुन उवाच ऋषिकेशं तदा वाक्यम् इदमहमहीपते सेनयोरुभयोर्मध्ये रथं स्थापयेमे अच्युत। यावदेतान् निरीक्षं योद्धुकामानवस्थितां कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्ये मे।